श्री गुरुभ्यो नमः हरि ओं श्री गणेशाय नमः श्रीमात्रे नमः ओं कामेश्वर मनप्रियायै नमः श्रीमद्देवी भागवत महापुराण मूल पारायणं स्कंदम 1 अध्यायम 20 धृतराष्ट्र आदियर उत्पत्ति ओं नमः चण्डिकायै ऋषयो वोचुः शुकस्तु परमां सिद्धिम् आप्तवान् देव सत्तमः किं चकार ततो व्यासः तन्नो ब्रूहि सविस्तरं सूत उवाच शिष्याभ्यासस्य येऽभ्यासन् वेदाभ्यासपरायणाः आज्ञामादाय ते सर्वे गता पूर्वं महीतले असितो देवलश्चैव वैशम्पायन एव च जैमिनिश्च सुमन्तुश्च गता सर्वे तपोधनाः तानेतान् वीक्ष्य पुत्रं च लोकान्तरितमप्युत व्यासशोकसमाक्रान्तो गमनाय करोन्मतिम् सस्मार मनसा व्यासः तां निषादसुतां शुभां मातरं जाह्नवीतीरे मुक्तां शोकसमन्वितां स्मृत्वा सत्यवतीं व्यासः त्यक्त्वा तं पर्वतोत्तमम् आजगाम महातेजा जन्मस्थानं स्वकं मुनिः द्वीपं प्राप्यात पप्रच्छ क्व गता सवरानना निषादास्तं समाचक्युः दत्ताराज्ञे तु कन्यका दशराजोऽपि सम्पूज्य व्यासं प्रीतिपुरस्सरं स्वागतेनापि सत्कृत्य प्रोवाच विहिताञ्जलिः दाशराज उवाच अद्य मे सफलं जन्म पावितं न कुलं मुने देवानामपि दुर्दर्शं यज्जातं तव दर्शनं सरस्वत्यास्तटे रम्ये चकाराश्रममण्डलं व्यासस्तपसमायुक्तः तत्रैवाससमाहितः सत्यवत्यासुतौ जातौ चन्दनोरमिदद्युते मत्वा तैभ्रातरौ व्यासः सुखमापवने स्थितः चित्राङ्गतप्रथमजो रूपवान् चतुर्तापनः बभुव नृपते पुत्रः सर्वलक्षणसंयुतः विचित्रवीर्यनामासौ द्वितीयसमजायत सोऽपि सर्वगुणोपेतः शन्दनो सुखवर्धनः गाङ्गेय प्रथमस्तस्य महावीरो बलादिकः तथैव तौ सुतौ जातो सत्यवत्यां महाबलौ शन्दनुस्तान् सुतान् वीक्ष्य सर्वलक्षणसंयुतान् हंस्ताजय्यमात्मानं देवादीनं अतः कालेन कियता शन्दनु कालपर्ययात् तद्व्याज देहं धर्मात्मा देही जीर्णमिवाम्बरं कालधर्मगतो राज्ञे भीष्मचक्रे विधानतः प्रेतकार्याणि सर्वाणि दानानि विविधानि च चित्राङ्गतं ततो राज्ये स्थापयामास वीर्यवान् स्वयं न कृतवान् राज्यं तस्माद्देववृतो भवत् चित्राङ्गदस्तु वीर्येण प्रमत्तः परदुःखतः बभुव बलवान् वीरः सत्यवद्यात्मज शुचिः अतैकदा महाबाहुः सैन्येन महतावृतः प्रचचार वनोद्देशान् पश्यन् वद्यान् मृगान् रुरोन् चित्राङ्गदस्तु गन्धर्वो दृष्ट्वा तं मार्गगं नृपम् उत्तत तत्राभूच्च महद्युद्धं तयोः सदृशवीर्ययोः कुरुक्षेत्रे महास्थाने 3 वर्षाणि तापसाः इन्द्रलोकमवापाशु गन्धर्वेण हतोरणे भीष्मश्रुत्वा चकाराशु तस्यैर्ध्वदैहिकं तदा गाङ्गेयकृतशोकस्तु मन्त्रिभिः परिवारितः विचित्रवीर्यनामानं राजेशं च चकारः मन्त्रिभिः बोधिता पश्चात् गुरुभिश्च महात्मभिः स्वपुत्रं राज्यकं दृष्ट्वा पुत्रशोकहतापि च सत्यवत्यति सन्तुष्टा बभूव वरवर्णिनी व्यासोऽपि भ्रातरं धृत्वा राजानं मुदितो भवत् यौवनं परमं प्राप्तः सत्यवत्या सुतः शुभः चकार चिन्तां भीष्मोऽपि विवाहार्थं कनीयसः काशीराजसुतास्तिस्रः सर्वलक्षणसंयुताः तेन राज्ञा विवाहार्थं स्थापिताश्च स्वयंवरे राजानो राजपुत्राश्च समाहूता सहस्रशः इच्छा स्वयंवरार्थं वै पूज्यमाना समागताः तत्र भीष्मो महातेजाः ता जहार बलेन वै निर्मत्य राजकं सर्वं रथेनैकेन वीर्यवान् सज्जित्वा पार्थिवान् सर्वांस्ता
पश्चाधाय महारथः बाहुवीर्येण तेजस्वी ह्याससादगजाह्वयं मातृवद्भगिनी वच्च पुत्री वच्चिन्तयान् किल तिस्र समानयामास कन्यका वामलोचनाः सत्यवत्ते कृत्वा विवाहसंभारं यदा वै भ्रातरं निजं विचित्रवीर्यं धर्मिष्ठं विवाहयति ता यदा तदा ज्येष्ठाभ्युवाचेदं कन्यका जाह्नवी सुतं लज्जामानासितापाङ्की तिसॄणां चारुलोचना गङ्गापुत्रगुरुश्रेष्ठ धर्मज्ञकुलदीपक मया स्वयं वरेशाल्वो वृतोऽस्ति मनसा नृपः वृदाहं तेन राज्ञा वै चित्ते प्रेम समाकुले यथा योग्यं कुरुवाद्य कुलस्यास्य परन्तप देनाहं वृतपूर्वास्मि त्वं च धर्मभृतां वरः फलवानसि काङ्गेय यथेच्छसि तथा कुरु सूत उवाच सर्वेषां मतमाज्ञाय गाङ्गेयो धर्मवित्तमः गच्छेति कन्यकां प्राह यथा रुचिवरानने विसर्जितात सा तेन गता शाल्वनिकेतनम् उवाच तं वरारोहो राजानं मनसेप्सितं विनिर्मुक्तास्मि भीष्मेण त्वन्मनस्केति धर्मतः आगतास्मि महाराज गृहाणाद्य करं मम धर्मपत्नी तवात्यन्तं भव मे नृपसत्तम चिन्तितोऽसि मया पूर्वं त्वयाहं न अत्र संशयः शाल्व उवाच गृहीता त्वं वरारोहे भीष्मेण पश्यतो मम रथे संस्थापिता तेन न रुदती विलपन्ती सा त्यक्ता तेन महात्मना पुनर्भीष्मं समागत्य रुदती चेतमब्रवीत् शाल्वो मुक्तां त्वया वीर न गृह्णाति गृहाण मां धर्मज्ञोऽसि महाभाग मर्याम्यन् यथाह्यहं भीष्म उवाच अन्यचित्तं कथं त्वां वै गृह्णामि वरवर्णिनि पितरं स्वं वरारोहे व्रज शीघ्रं विराकुला तथोक्ता सा तु भीष्मेण जगाम वनमेव हि तपश्चकार विजने तीर्थं परमपावने द्वे भार्ये चातिरूपाढ्ये तस्य राज्ञो बभूवतुः अम्बालिका च अम्बिका च काशीराजसुते वर्षाणि नवराजेन्द्र कुर्वन् क्रीडां मनोरमां प्रपासौ मरणं भूयो गृहीतो राजयक्ष्मणा मृते पुत्रे अतिदुःखार्ता जाता सत्यवती तदा कारयामास पुत्रस्य प्रेतकार्याणि मन्त्रिभिः भीष्ममाह तदैकान्ते वचनं चाति दुःखिता राज्यं कुरु महाभाग पितुस्ते शन्तनो सुत भ्रातुर्भार्यां गृहाण त्वं वंशं च परिरक्षय यथा न नाशमा याति ययाते वंश इत्युत भीष्म उवाच प्रतिज्ञा मे धृता मातः पितर्ते या मया कृता नाहं राज्यं करिष्यामि न चाहं सूत उवाच तदा चिन्ता तु राजाता कथं वंशो भवेदिति नालसाध्ये सुखं मह्यं समुत्पन्ने ह्यराजके गाङ्गेयस्तामुवाचेदं मा चिन्तां कुरु भामिनी पुत्रं विचित्रवीर्यस्य क्षेत्रजं चोपपादय कुलीनं द्विजमाहूय वद्वां सह नियोजय नात्र दोषोऽस्ति वेदेऽपि कुलरक्षाविदौ किल पौत्रं चैव समुत्पाद्य राज्यं देहि शुचिस्मिते अहं च पालयिष्यामि तस्य शासनमेव हि तच्छ्रुत्वा वचनं तस्य कानीनं स्वसुतं मुनिं जगाम मनसा व्यासं द्वैपायनमकल्मषं स्मृत भीष्मेण पूजितः कामं सत्यवत्या च मानितः तस्थौ तत्र महातेजा विधूमोऽग्निरिवापरः तमुवाच मुनिं माता पुत्रमुत्पादयाधुना
क्षेत्रे विचित्रवीर्यस्य सुन्दरं तव वीर्यजं व्यासश्रुत्वा वचो मातुराप्तवाक्यममन्यत ओमित्युक्त्वा स्थितस्तत्र ऋतुकालमचिन्तयत् अम्बिका च यदा स्नाता नारी ऋतुमती तदा सङ्गं प्राप्य मुने पुत्रमसुदान्तं महाबलं जन्मान्तं च सुतं वीक्ष्य दुःखिता सत्यवत्यपि द्वितीयां च वधूमाह पुत्रमुत्पादयाशु वै ऋतुकाले त सम्प्राप्ते व्यासेन सोऽपि पाण्डुसुतो जातो राज्ययोग्यो न सम्मतः पुत्रार्थे प्रेरयामास वर्षान्ते च पुनर्वधूम् आहूय च ततो व्यासं सम्प्रार्थे मुनिसत्तमं प्रेषयामास रात्रौ सा शयनागारमुत्तमं न कथा च वधूस्तत्र प्रेष्या सम्प्रेषिता तया तस्यां च विदुरो जातो दास्यां धर्मां शतशुभः एवं व्यासेन ते पुत्रा धृतराष्ट्रादयस्त्रयः उत्पादिता महावीरा वंशरक्षणहेतवे एतद्वत्सर्वमाख्यातं तस्य वंशसमुद्भवं व्यासेन रक्षितो वंशो भ्रातृधर्मविधानगाः इति श्रीमद्देवी भागवतमहापुराणे अष्टादशसाहस्र्यां संहितायां प्रथमस्कन्धे धृतराष्ट्रादीनमुत्पत्तिवर्णनं नाम विंशोऽध्यायः इति प्रथमस्कन्धः समाप्तः। ओं श्रीजगदम्बार्पणमस्तु।